ಭಾರ್ಗವಣ್ಣ, ಹೇಳ. ಈ ವರ್ಷದ ವಾರ್ಷಿಕೋತ್ಸವ ಎಷ್ಟ್ ಚಲೋ ನಡೀತಾ ಇದ್ವಲ್ದ. ಅದ್ಯಾರು ನೋಡಿದ್ವಿಲ್ಲ. ನಾ ಕೇಳದ್ ಬರೀ ನಾಟಕ ಅಲ್ಲ, ಸಂಸ್ಕೃತ ನಾಟಕ. ಹಂಗಾರಿಲ್ಯೋ. ಹಂಗಾರೆ ನಿಂಗೆ ಹೇಳಿ ಮಾಡಿಸ್ದಂಗಿದ್ದು ನೋಡು. ಈ ಬಾರಿಯ ನಮ್ಮ ಶ್ರೀಧರ್ ಸಂಸ್ಕೃತ ಪಾಠಶಾಲೆ ಮಕ್ಕ ಭಾಸಕವಿ ವಿರಚಿತ ಕರ್ಣಭಾರಂ ಹೇಳು ನಾಟಕದ ಒಂದು ಭಾಗ ಮಾಡ್ತಿದ್ವಡ. ನೋಡ್ಕಬಪ್ಪನ. ಹಾ, ಓಹ್ ಚಲೋ ಆಗೋತ್ತು ಹಂಗಾರೆ. ನಿಂಗ್ ನೋಡೋಳಿದ್ವಲ್ದ. ಹೌದು ಅನ್ನಲ್ಲಿ. ಹಂಗಾರೆ ಕರಿಯವ್ರನ್ನ ಸ್ಟೇಜ್ಗೆ. ಇದೀಗ ಶ್ರೀಧರ್ ಸಂಸ್ಕೃತ ಪಾಠಶಾಲೆಯ ವಿದ್ಯಾರ್ಥಿಗಳಿಗಾಗಿ ಈ ವೇದಿಕೆ. आर्य मिश्रान एवं विज्ञापयामि। आर्य मिश्रान एवं विज्ञापयामि। किन्नु खलु विज्ञापन समये शब्दः एव श्रूयते। पश्यामि पश्यामि। किमिति निवेद्यते। अंगराजः कर्णः युद्धकुशलः अभूत्। केन? परशुरामेण। ब्राह्मण विद्यार्थिनाम् एव गुरुः परशुरामः कर्णं शिक्षितवान्। अरे आश्चर्यम् आश्चर्यम्। भगवन् एषः कर्णः नमस्करोतु। आयुष्मान् भव। कः असि? किमर्थम् आगतोऽसि? अहं कर्णः युद्धविद्याकाङ्क्षी भगवन्तम् उपागतोऽस्मि। तात अहं ब्राह्मणेषु एव उपदेशं करिष्यामि। नान्येषु श्रप्ताः क्षत्रियाः अस्मान् नानुमन्यन्ते। नाहं क्षत्रियः भगवन्, शिष्योऽहं भगवतः। तथास्तु।
ಬೇಡ. एवं प्रच्छन्न क्षत्रियः कर्णः परशुरामसकाशे अस्त्रशस्त्रविद्यां कृत्स्नाम् अभ्यस्यति। एकस्मिन् दिने फलमूलसमित् आहरणाय गतवता गुरुणा सह अनुगतः कर्णः पुत्र शान्ताः वयम् अत्रैव किञ्चित् विश्रामः। यथा ज्ञापयति गुरुदेव। एकस्मिन् वृक्षमूले कर्णस्य अंके परशुरामः विरामं स्वीकुर्वन् निद्रावशम् आगच्छति। ततः वज्रमुखनाम्ना क्रमिणा दष्टः कर्णः केयं कृमिः मां दशन् वर्तते। गुरुः अत्र सुखेन निद्राति। यदि अहं वेदनया उत्तिष्ठामि तर्हि गुरोः विश्रान्तिः भग्नः भविष्यति। किं करोमि? अस्तु, गुरोः निद्रान्तपर्यन्तम् एवमेव उपविशामि। किञ्चित् कालानन्तरं विश्रमितः गुरुः निद्रया उत्तिष्ठति। न त्वं ब्राह्मणः नूनं क्षत्रियः वञ्चितोऽहं त्वया नृशंसेन। क्षम्यतां भगवन्, क्षम्यतां। विद्याकाङ्क्षिणा मया एवम् अभिहितम्। काले विफलाः ते अस्त्राः भवन्तु। क्षम्यतां, मम अपराधं क्षम्यतां। विद्याकाङ्क्षिणा मया द्रोणेन परित्यक्तेन एवम् अपराधः कृतं, क्षम्यताम्। पुत्र, यावत् शल्यः भवतां सारथिः भवति तावत् अस्त्राः सफलाः भवन्ति, सफलाः भवन्ति। अनुगृहीतोऽस्मि भगवन्। अंगराजाय कर्णाय युद्धकालः उपस्थितः इति निवेद्यताम्। अरे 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 कर्णाय युद्धः कालः उपस्थितः। युद्धप्रमुखस्य सेनाध्यक्षस्य अभूतपूर्वं युद्धोत्साहः। अहम् उपसरामि।
शल्यराज यत्र असौ अर्जुनः तत्र मम रथः चोद्यत। तथैव अस्तु। पूर्वं कुन्त्यां समुत्पन्नस्य राधेयः इति प्रसिद्धस्य मम कर्णस्य सहोदराः खलु पाण्डवाः युधिष्ठिरादयः। धिक् कष्टं कष्टं। भो शल्यराज, जानाति खलु भवान् मम अस्त्रस्य वृत्तान्तम्? क्षत्रियक्षेत्रे जनितस्यापि मम अस्त्रप्रयोगे कौशले सत्यपि परशुरामेण गुरूणां शप्तोऽहम्। इदानीं परीक्षामहे मम अस्त्रस्य बलम्। एते निर्वीर्याः इव दृश्यन्ते। अतीव दुःखस्योऽयं विषयः। शल्यराज, अलं दुःखेन युद्धः न निष्फलः। यतो हि जित्वा लभते यशः, हतोऽपि स्वर्गं लभते। शल्यराज, यावद्रथमारोहावः। शल्यराज, यत्र असौ अर्जुनः तत्रैव मम रथः चोद्यत। भोः कर्ण, महत्तरां भिक्षायाचे। भवते भिक्षां देहि, भवते भिक्षां देहि। अये वीर्यवान् शब्दः। सः विप्रः आहूयताम्। न न, अहमेव आह्वयामि। भगवन् इतः, भगवन् इतः आगच्छति। भगवन् इतः। भोः कर्ण, महत्तरां भिक्षां याचे। दृढं प्रीतोऽस्मि भगवन्। कर्णोऽहं भगवन्तं भवन्तं नमस्करोमि। खिन्न खलु मया वक्तव्यं? यदि दीर्घायुर्भव इति वक्ष्ये तर्हि सः दीर्घायुः भविष्यति। यदि न वक्ष्ये मूढः इति मां परिभावयति। अतः किन्नु खलु वक्ष्ये? भवतु दृष्टम्। भोः कर्ण, सूर्य इव चन्द्र इव हिमवान् इव सागर इव तिष्ठतु देशः। भगवन्, किन्नु खलु वक्ष्ये दीर्घायुर्भव इति? अथवा एतदेव शोभनं? यतः हतेषु देहेषु यशः एव खलु मानवं जीवयति। भगवन्, किमिच्छसि? किमहं ददामि? महत्तरां भिक्षां याचे। भगवन्, महत्तरं काञ्चन शृङ्गं गोसहस्रं ददामि। गोसहस्रमिति? मूर्तकं क्षीरं पिबामि। नेच्छामि कर्ण, नेच्छामि। किं नेच्छति भगवन्? बहुसहस्रम् अश्वं ते ददामि। अश्वं दास्यति? मूर्तकम् आरोहामि। नेच्छामि कर्ण, नेच्छामि। किं नेच्छति? तर्हि गजवृन्दं ददामि। गज इति? मूर्तकम् आरोहामि। नेच्छामि कर्ण, नेच्छामि। अपर्याप्तं कनकं ददामि वा? गृहीत्वा गच्छामि। नेच्छामि कर्ण, नेच्छामि। जित्वा पृथिवीं ददामि वा? पृथिव्या किं करिष्यामि? नेच्छामि कर्ण, नेच्छामि। शिरः छित्त्वा ददामि वा? शान्तं पापं, शान्तं पापं। न भेतव्यं, न भेतव्यं। प्रसीदतु भवान्। अङ्गैः सहैव जनितं मम देहरक्षाः। देवासुरैरपि अभेद्यमिदं महास्त्रैः। देयं तथापि कवचं सह कुण्डलाभ्यां। प्रीत्या मया भगवते रुचितं यदि स्यात् मम अङ्गैव सह जनितं
देवासुरैरपि अभेद्यं कुण्डलाभ्यां सह कवचं प्रीत्या दातुम् इच्छामि। स्वीकरोतु। ददातु ददातु। एष एव अस्य कामः। किन्नु खलु कपटबुद्धेः कृष्णस्य उपायः? सोऽपि भवतु। धिक् अयुक्तम् अनुशोचितुं नास्ति संशयः। गृह्यतां भगवन्। Action. अंगराज नदातव्यं नदातव्यं। शल्यराज अलं वारयितुं पश्यतु। दाने सर्वं प्रतिष्ठितं। शिक्षा क्षयं गच्छति कालपर्यया। सुबद्धमूला निपतन्ति पादपाः। जलं जलस्थानगतं च हृष्यति, परन्तु हुतं च दत्तं च तथैव तिष्ठति। तस्मात् गृह्यताम्। एते गृहीते अर्जुन विजयार्थं सर्वदेवैः यत् सम्प्रार्थितम् इदानीं मया अनुष्ठितम्। इदानीम् अहम् ऐरावतमारुह्य स्वस्थानं गच्छामि। अंगराज भवान् वञ्चितः खलु? केन? शक्रेण। न न, मया शक्रः खलु वञ्चितः। भोः कर्ण, कवचकुण्डलग्रहणात् पश्चात्तापेन पुरन्दरेण अनुग्रहीतोऽस्मि। पाण्डवेषु एकस्य वधार्थं विमला नाम शक्ति आयुधम् इदं स्वीकरोतु। धिक्! दत्तस्य किमपि न प्रतिगृह्णाति। ब्राह्मणवचनात् ह्यताम्। ब्राह्मणवचनमिति मया कदापि न अतिक्रान्तम्। अस्त्रं कदा प्राप्नोमि? यदा स्मरसि तदा लभस्व। अस्तु, अनुगृहीतोऽस्मि। भाडम्